मम नाम विश्वासः। कतयोश्चलच्चित्रयोः अहं प्रदर्शितवान् देवनागरीटङ्कनाय संस्कृतलेखननिमित्तं जीमेल् मध्ये काव्यव्यवस्थापेक्षिता इति। इदानीं विविधानां क्लिष्टानां संस्कृताक्षराणां टङ्कनं कथं स्पष्टतया सूच्यते आङ्ग्लाक्षरटङ्कनयन्त्रेण इति प्रदर्शयामि। किं नाम अनेके नियमाः स्वाभाविकाः एव सन्ति। उदाहरणाय यथा अत्र सूचिताः ककारस्य लेखनाय के ए इति लेखनम् इति टङ्कनं, गकारस्य लेखनाय जि ए इति टङ्कनं, जकारस्य लेखनाय जे ए इति टङ्कनं, तत्सर्वं स्वाभाविकमेव। एवमेव महाप्राणस्य टङ्कनमपि बहुधा साधारणमेव। जे हेच् जि हेच् पि हेच् इत्येतेषां टङ्कनेन झ घ फ इत्येतेषाम् उत्पत्तिः भवति। तथैव याराल वा इत्येतेषाम् उत्पत्तिः अपि बहु साधारणमेव, स्वाभाविकमेव। वै ए आर् ए एल् ए वि ए इति करणीयमेव। परन्तु केचन विशेषनियमाः सन्ति, तत्र अवधानं किञ्चिदधिकं दातव्यं। किमर्थं चेत् ते स्वाभाविकाः न सन्ति। प्रथमं सुलभान् अस्वाभाविकनियमान् इच्छामि। इकारस्य लेखनाय यथा भवन्तः ऊहेयुः ऐ इति लेखनं भवति, परन्तु दीर्घ ईकारस्य लेखनाय ऐ ऐ इति टङ्कनं करणीयम् अथवा अप्पर् केस् ऐ इत्यस्य टङ्कनं करणीयं भवति। आङ्ग्लभाषायां यदा भवन्तः डबल् इ पश्यन्ति तदा सि उदाहरणाय सि सीसा इत्येतेषु ईकार श्रूयते यदा द्विवारं लोवर् केस् ई आगच्छति। परन्तु अस्मिन् तन्त्रांशे तथा न भवति। यदि ई इ इति टङ्कनं क्रियते ह्रस्व एकारः उत्पन्नः भवति देवनागर्यां। तत् अतः दीर्घीकारलेखनाय डबल् ऐ अथवा केपिटल् ऐ इत्यस्य उपयोगः करणीयः। एकारस्य लेखनाय इ इति करणीयं भवति, इ अथवा केपिटल् इ अपि समीचीनम्। तद्विहाय ऐ इत्यस्य टङ्कनं यथा साधारणमस्ति, अस्मिन् किमपि विशेषः नास्ति। ए ऐ इति टङ्कनं करणीयं, कै इति लेखनाय के ए के ए ऐ इति टङ्कनं करणीयं भवति। ऋकारस्य स्वरस्य टङ्कनाय केपिटल् आर् इत्यस्य टङ्कनं करणीयं भवति। ऋकारः रेफात् भिन्नः, रेफस्य टङ्कनाय स्माल् आर् लोवर् केस् आर् इत्यस्य टङ्कनं आवश्यकं भवति। दीर्घऋकारस्य क्षम्यतां प्लुतऋकारस्य, संस्कृते खलु प्लुतऋकारः अस्ति दीर्घऋकारः नास्ति, प्लुतऋकारस्य टङ्कनाय केपिटल् आर् इति टङ्कनं करणीयं भवति। एवम् इदानीं काञ्चन क्लिष्टान् व्यञ्जनाक्षरान् पश्यामः। अक्षरं वा अक्षरः इति सम्यक् न जानामि, क्षम्यताम्, अहं पुल्लिङ्गवत् व्यवहरामि अस्मिन् चलच्चित्रे। चकारस्य टङ्कनाय सि ए इति चकारस्य उत्पत्त्यै सि ए इति टङ्कनं करणीयं पर्याप्तं भवति। सि हेच् ए इत्यपि कर्तुं शक्नुतः यूयं। तद्विहाय खकारस्य महाप्राणीयस्य टङ्कनाय केपिटल् सि ए इति करणीयं भवति अथवा केपिटल् सि हेच् ए इति टङ्कनं करणीयम्। तवर्गस्य टङ्कनं यथा साधारणं भवति, टि टि हेच् डि डि हेच् एन् इत्येतेभ्यः थ द ध न इत्येतेषु यानि व्यञ्जनानि श्रूयन्ते तेषाम् उत्पत्तिः भवति। सर्वत्र लोवर् केस् अत्र ईक्षन्तां। तदेव टकारस्य उत्पत्त्यै टवर्गस्य उत्पत्त्यै प्रथमाक्षरः सर्वदा अप्पर् केस् भवति। उदाहरणाय अप्पर् केस् टि इत्यस्य टङ्कनेन टकारस्य उत्पत्तिः भवति। अपर् केस् टि लोवर् केस् हेच् इत्यस्य टङ्कनेन ठकारस्य उत्पत्तिः भवति। एवमेव विशिष्य नकारस्य उत्पत्त्यै केपिटल् एन् अप्पर् केस् एन् इत्यस्य प्रयोगः करणीयः। दक्षिणभारते बहुधा थकारस्य लेखनाय टि हेच् इति लिखन्ति। उदाहरणाय मम मातुः नाम नागरत्ना इति,
परन्तु भूता प्रायः सा टी हेट इति लिखेत् इन्ने जी ए आर ए टी हेट इन्ने इति भवत् इति तस्याः अभ्यासः स्यात् उदाहरणाय दिस् इत्यत्र टी हेच् एस् इत्येव अस्ति खलु परन्तु अस्मिन् तन्त्रांशे यदि तथा क्रियते चेत् तदा दोषः भवति दोषाय भवति किमर्थं चेत् महाप्राणीयस्य थकारस्य उत्पत्तिः जायते खलु तद्विहाय एतद् भ्रान्तिः किञ्चित् निष्कासयामि अतः तकारस्य लेखनाय स्मरन्तां भवन्तः स्मार्यन्तां भवद्भिः यत् लोवर् केस् टि इत्यस्य टङ्कनं करणीयं भवति अन्यः उदाहरणं कटाक्ष इति लेखनाय अपर् केस् टि इत्यस्य लेखनं अपेक्षितं भवति षकारस्य अग्रे अवर्ग्यव्यञ्जनानाम् अवर्ग्यव्यञ्जनयोः द्वयोः दर्शनं कुर्मः षकारस्य लेखनाय एस् एच् ए अथवा झि इत्यस्य उपयोगः कर्तुं शक्नुमः मूर्धन्य षकारस्य लेखनाय केपिटल् एस् अथवा अप्पर् केस् एस् हेच् ए इत्यस्य टङ्कनम् अपेक्षितं मकारस्य वयं तु जानीमः मकारस्य टङ्कनाय एम् इति लोवर् केस् एम् इत्यस्य टङ्कनं पर्याप्तं परन्तु अनुस्वारस्य लेखनं कथं करणीयं तन्निमित्तम् अप्पर् केस् एम् इत्यस्य टङ्कनं पर्याप्तं भवति जि ए एम् जि ए केपिटल् एम् इत्यस्य टङ्कनेन गम् इति अनुस्वारस्य लेखनं अनुस्वारस्य उत्पत्तिः भवति केपिटल् एम् इत्यस्मात् जि ए एम् इति अलिखिष्यं चेत् गम् इति उत्पत्तिः अभविष्यत् अन्ते मकारः अनुस्वारः न एवमेव विसर्गस्य उत्पत्त्यै केपिटल् हेच् इत्यस्य उपयोगः क्रियते डि हेच् ओ केपिटल् हेच् अथवा अपर् केस् हेच् इत्यस्य टङ्कनेन भोः इति उत्पत्तिः भवति एवञ्च अन्ते पश्यामः वर्गीयव्यञ्जनानां पञ्चमानां छवर्गस्य पञ्चमस्य च कवर्गस्य पञ्चमस्य टङ्कनं कथं करणीयम् इति शङ्कर इति यथा स्वाभाविकं लिखन्तु एस् एच् एन् के ए आर् ए इति लिखन्तु तदेव पर्याप्तम् अस्मिन् तन्त्रांशे तस्मात् एन् के इत्येतत् ङकारः भवति तथैव एन् जे इत्येतत् ङकारः भवति एवं मञ्जु इति लिखितुं मण्ढु इति एम् ए एन् जे यु इति एव पर्याप्तं कदाचित् व्याकरणाभ्यासे आवश्यकं भवति व्याकरणशिक्षां व्याकरणशिक्षायां स्वतन्त्ररूपेण कदाचित् आगच्छन्ति एव कवर्गस्य अनुनासिकः ङकारः तल्लेखनाय टिल्डा एन् अपर् केस् एन् इति लेखनं पर्याप्तम् टिल्डा लोवर् केस् एन् इत्यस्य लेखनं ङकारम् उत्पादयति एवञ्च ज्ञानी सर्वज्ञः शास्त्रज्ञः शस्त्रज्ञः इत्येतेषु बहुषु शब्देषु यकारः श्रूयते तत्र संयुक्ताक्षरः प्रथमं जकार तदनन्तरं यकार एतयोः संयोगः भवति सुलभलेखनाय वयं किं कुर्मः जे एन् इति टङ्कनं कुर्मः तस्मात् ङकारस्य उत्पत्तिः भवति अन्ते दण्डस्य लेखनं कथं करणीयं पैप् इति कीबोर्ड् मध्ये अस्ति डिलेट् इत्यस्य अधः बेक् स्पेस् इत्यस्य अधः बेक् स्लाश् इत्यस्य उपरि एण्टर् की उपरि एव पैप् सिम्बल् अस्ति खलु तस्य टङ्कनं कुर्मश्चेत् अत्र दण्डस्य उत्पत्तिः भवति द्विवारं कुर्मः चेत् द्विदण्डस्योत्पत्तिः भवति एवम् उक्त्वा अहं वदामि केवलं दशानां नियमानाम् एव स्मरणम् अपेक्षितं बहु क्लिष्टः नास्ति केचन वदन्ति ओ ऐट्रान् बहु क्लिष्टमस्ति अथवा हार्वर्ड् कटक् बहु क्लिष्टमस्ति इति वदन्ति एतयोः सम्मिश्रणेन बहु सरलं सरला नियमसूचिः अस्माभिः कल्पिता वर्तते भवन्तः पश्यन्तु एतत्तु किमपि नूतनं नास्ति बहुकालात् एव
ट्रान्स् इति व्यवस्था प्रसिद्धा अस्ति, तथैव हार्वर्ड् कटर् इत्यपि व्यवस्था प्रसिद्धा अस्ति। तयोः कञ्चन सम्मिश्रणं किञ्चन सम्मिश्रणमेव अत्र कल्पितं वर्तते। सम्पूर्णविवराय विकिपीडिया पश्यन्तु, देवनागरी ट्रान्स्लिटरेशन् इति कश्चन सूचिः वर्तते, तत्र स्पष्टतया लिख्यते, बहु सुलभं। तयोः सम्मिश्रणमेव अत्र लक्ष्यते यत् मया सूचितं। केवलं दश दश उपदशा एव स्वाभाविका विशेषनियमः स्मर्तव्याः अस्माभिः, स्पष्टतया वेगेन देवनागरीलेखनाय जिमेल् इत्यस्मिन् संस्कृतलेखने। भवतु, अत्र अहं विरमामि, धन्यवादः।